गङ्गालहरी श्लोकक्रमाङ्क एकसः समृद्धं सौभाग्यं सकलवसुधाया किमपि तन् महेश्वरियं लीना जनितजगतः खण्डपरशोः श्रुतीनां सर्वस्वं सुकृतमथ मूर्तं सुमनसां सुधासोदरीयन्ते सलिलमशिवन्न शमयतु दरिद्राणां दैन्यं दुरितमथ दुर्वासनरुधां द्रुतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिम् अपि विद्या द्रुमगलनदीक्षा गुरुरिह प्रवाहस्ते वारां दिशतुनह दिशतु नः उदञ्चन्मार्तण्डस्फुटकपटहेरम्भजननी कटाक्षव्याक्षेप क्षणजनितसङ्क्षोभनिवहा भवतु त्वं गन्तो हरशिरसि गङ्गातनुभुवः तरङ्गा दुरितभयभङ्गाय भवतां तवालम्बादम्ब स्फुरदलघुगर्वेण सहसा मया सर वज्ञा सरणिमथनीता सुरगणाः इदानीमौ दास्यं भजसि यदि भागीरथि तदा निरादारकेशाह कथयहारोदि पुरः स्मृतिं याता पुंसा मकृतसुकृतानामपि चया हरन्त्यन्तस्तन्द्रां त्रिमिरमिव चन्द्रांशुसरणि इयं सा ते मूर्ति सकलसुरसंसेव्यसलिना ममान्तस्सन्तापं त्रिविधमपि पापं च हरताम् अपि ज्यं राज्यं तृणमिव परित्यज्य सहसा विलोलद्वानीरं तव जननि धीरं श्रितवतां सुधातस्वादीय सलिलभरमातृप्तिपिबतां जनानामानन्द परिहसति निर्वा पदविम्